हरि शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिम्। यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम। हरिः ओम्। पुरुषोत्तम प्राप्ति योगः श्री भगवानुवाच ऊर्ध्वमूलमधश्चामम् अश्वत्थं राहुरव्ययम् छन्दांसि यस्य वर्णानि यस्तं वेद स वेदवित् अधश्चोत्तमं प्रस्तुतास्तस्य शाखा पुनः सौदांसि यस्तवादाः अधश्च मूलानि अनुसन्ततानि कर्मानुवर्तीनि मनुष्यलोके रूपमस्येह ततोपलभ्यते नान्तो रथादिर्नसंप्रविष्टा अश्वत्थमेनं सुविरूढमूलम् असङ्गहस्तेन गुणेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ते भूयः तमेव साध्यं पुरुषं प्रपद्ये। यतः प्रौचि प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मविद्याविनिरुद्धकामाः वन्दे विमुक्ता सुखदुःखसंज्ञै। गच्छन्तमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तत्ताम परमं मम। अमेवांशो जीवलोके जीवभूतसनातनः मनस्तष्टानि इन्द्रियाणि प्रकृतिस्थानि कर्षति उत्क्रामन्तं शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अनिष्टाय मनश्चायं विषयानोपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानां पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो यत्कृतात्मानो। नैनं पश्यन्ति ते यतः